यामाहु सर्वबीज प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नः तनुभिरवतु वः ताभिरष्टाभिरीश। किम क्यों कथि बोलते वहाँ किमपि श्रूयते श्रूयते। आम महेंद्रगढ़स्थ हरियाणा संस्कृत विश्वविद्यालये आयोजितायाम् अन्ताराष्ट्रीय शोध संगोष्ठ्याम् अद्य पंचमे दिवसे मुख्यातिथित्वेन समुपस्थिता गुरुवर्यः श्रीमन्तः विनयचंद्र पांडे महाभागा अच सारस्वतातिथित्वेन अत्र समागतः श्रीमन्तः गिरधारी पंडा महोदया अस्य विश्वविद्यालयस्य संस्कृत विभागाध्यक्षा आदरणीय रमणीय महाभागा अस्य कार्यक्रमस्य संचालकः माम अत्र आहूतवन्तः श्रीमन्तः विपिन चंद्र झा महाभागा अन्ये च ये श्रोतारः सन्ति सर्वान् प्रणमामि। आचार्येभ्यो चरणकमलेभ्यो नमो नमः। एवं यथामति यत्किञ्चित् यदा कालं किञ्चित् वक्तुमिच्छामि। मम विषय वर्तते छात्राणां कृते तकनीकी ज्ञानस्य महत्त्वम् इति विषयम् अवलम्ब्य किञ्चित् वच्मि। वयं जानीमः संस्कृतस्य प्रतिष्ठे द्वे संस्कृतिं संस्कृतिस्तथा इति संस्कृतस्य विराट स्वरूपस्य सहजतया एव अनुमानं वयं कर्तुं शक्नुमः। संस्कृत भाषा एव सा समृद्धा भाषा वैदिक कालात् आरभ्य इदानीम् आधुनिक कालं यावत् भारतस्य सांस्कृतिक प्रवाहं स्वात्मनि आत्मसात् करोति। अस्माकं राष्ट्रस्य प्रथम प्रधानमंत्री पंडित जवाहरलाल नेहरू उक्तवान् यत् if I was asked what is the greatest treasure which India possesses and what is her finest heritage, I would answer unhesitantly, it is Sanskrit language and literature and all that it contains. इदम आश्चर्य यह सर्वासां भारतीय भाषाणां यथा बंगला मराठी इत्यादि आर्य भाषाणां अच्छा तमिल तेलुगु इत्यादि द्रविड़ भाषाणां भी वर्णमाला क्रमेण सदृश एव अस्ति। स्वराणां व्यञ्जनानां कैच टैच वर्गाणां विभाजनं समानमेव वर्तते। अस्य कारणम् इदमेव अस्ति यत् संस्कृतभाषायाः वर्णक्रमम् एव सर्वा भाषा स्वीकृतवत्यः। पाणिनि प्रणीत व्याकरणे वर्णभाषायाः माहेश्वर सूत्रेषु स्वरादिक्रमं तदेव अस्ति। पाणिनीय व्याकरणस्य सर्वमान्यतया देशस्य अस्य सर्वाणि भाषाभिः संस्कृतस्य वर्णक्रमः स्वीकृतः। अयमेव आधारो यद् यदि वर्तमान समये वर्णक्रमः संस्कृत भाषा वर्णक्रमानुसारं स्यात् तर्हि सुविधाजनकं भविष्यति। संस्कृत भाषा आधारित वर्णक्रमो अयं स्वैच्छिको निराधारो वा नास्ति अपितु वैज्ञानिक आधार प्रतिष्ठापितः अस्ति। संस्कृत शब्दावली प्रायः समस्तासु आर्य भाषासु विपुल परिणामे प्राप्यते। संस्कृतस्य विपुल साहित्यमपि सर्वत्र अस्ति। राष्ट्रस्य शिक्षा पद्धत्या भाषा शिक्षणस्य च किं स्वरूपं किं च भविष्यं स्यात् इति विषये कोऽपि सैद्धान्तिको निर्णयः स्पष्टरूपेण न प्रकटितः। विभिन्न आयोगैः विभिन्नाभिः समितिभिः विभिन्नाभिः सम्मेलनैः एकमत्यं न प्रकटितं यत् भाषा शिक्षायाः का पद्धतिः प्रयुज्य शिक्षाक्रमे भाषा शिक्षणक्रमे प्रत्येकजनः स्वकीय मतानुसारम् उत्तरन्ति। संस्कृत भाषा कस्यापि प्रदेशस्य एकस्य भाषा अस्ति इति स्वीकर्तुं न शक्यते। संस्कृत भाषा मातृस्त्रीय भाषा इति विपुलार्थते अहं प्रकृतमनुसरामः अद्यापि वर्तते। वयं जानीमः एव भारतवर्षे पाश्चात्यपद्धतिम् आश्रित्य विश्वविद्यालयानां स्थापना 1854 वर्षे कलकत्ता विश्वविद्यालयस्य 1800 संवत्सरे मद्रास विश्वविद्यालयस्य 1858 तमे अब्दे मुंबई विश्वविद्यालयस्य स्थापना समभवत्। तदा लॉर्ड मैकाले जनस्य बहुचर्चित शिक्षा नीति क्रमे
एतासु सर्वासु विश्वविद्यालयेषु शिक्षा माध्यमे आंग्ल भाषा एव आसीत्। यत्र संस्कृतस्य विषयस्य अध्यापनं भवति स्म तस्य पाठन माध्यमो अपि आंग्ल भाषा एव आसीत्। 1918 कलकत्ता विश्वविद्यालये स्नातकोत्तर विषय रूपे हिंदी विषयं स्वीकृतं। तस्य स्वीकृतौ अपि तस्य परीक्षायाः माध्यमे आंग्लभाषा एव आसीत्। हिंदी भाषायाम् अन्यासु च भारतीयभाषासु उच्चशिक्षायां काठिन्यम् एवम् अस्ति यत् विज्ञान, अर्थशास्त्र, राजशास्त्र इत्यादि स्तरीयपुस्तकानाम् आसु भाषासु अभावस्य अस्य कारणम् एवमेव यत् वैज्ञानिक शब्दावली अंग्रेजी भाषायां सत्वात् अन्यासु भाषासु च अभावात्। उच्च शिक्षा शब्दावली तदापि अपेक्षिता आसीत्, वर्तमाने भी अपेक्षिता, या ही सर्वाभ्य भारतीय भाषाभ्य उपयोगिनी स्यात्। अतः संस्कृतनिष्ठ ज्ञान विज्ञान शब्दावली संकलनस्य प्रयासः सततं वर्धते प्राप्तवान्। भारतीय सर्वकारेण हिंदी भाषायाः शब्दावल्याः उद्विकासस्य प्रयासः समारब्धः, या ही सर्वासां भारतीय भाषाणां तकनीकी शब्दावली भूत्वा समग्रस्य राष्ट्रस्य शिक्षा व्यवस्थाम् एकसूत्रे स्थापयेत्। विज्ञान विषये, अभियांत्रिक विषये इत्यादिषु शब्दकेशेषु 95% शब्दाः संस्कृत भाषायाः एव आसन्। शब्दावली आयोगस्य प्रारम्भिकम् उद्देश्यम् इदमेव आसीत् यत् ईदृशी शब्दावली निर्मिता स्यात् या हि समग्रे अस्मिन् देशे सर्वेषु च प्रान्तेषु भारतीय भाषा उच्च शिक्षा माध्यम करने हेतु स्यात्। अतः विज्ञानस्य द्विनामी शब्दावली, द्विनामी पदावली आयोगेन से स्वीकृता, या लैटिन भाषा में निर्मिता आसीत्, अंतर्राष्ट्रीय स्तर पर परिख्याता। परिणाम इत्यादि वाचकं तानि एव किलोमीटर, मीटर इत्यादि संस्थापितानि, परम अन्या सर्वा संस्कृतनिष्ठा एव निर्धारिता। वयं जानीमः यत् संस्कृत भाषायां वैज्ञानिक प्राणिशास्त्र, वनस्पति शास्त्र, भौतिक इत्यादि प्रतिशत शब्दाः पुरा काले विद्यमानाः आसन्। आयुर्वेदीय द्रव्यगुण विवेचन प्रसंगे सर्वासां वनस्पतीनां स्पष्टं विवरणं प्राप्यते। लैटिन द्विनाम पदावली अपि अनेक शब्दाः तत् आधारीकृत्य एव स्वीकृता। अशोक इत्यर्थे सरका अशोक, देवदारू इत्यर्थे शीर्ष देवदारू, चंपा इत्यर्थे बाइकेलिया चंपका, कदम्ब इत्यर्थे कैंडुम इंडिका इत्यादि नामानि स्वीकृतानि। भौतिक विज्ञाने गणतंत्रवाचका अनेका संज्ञा वर्तन्ते। यथा लॉ मोशन अर्थात गति सिद्धांत, मोशन अर्थात गति। अस्माकं भाषायां गत्यर्थम् अनेका शब्दाः सन्ति। या गति अपरिमेया स्यात् तस्य कृते जव इति, या परिमेया गति अस्ति इति तस्य कृते वेग इति। अज रय शद एतत् वयं जानीमः। अस्मिन् पद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठम्। अत्र मनसा से जव शब्द यह अपरिमेयो यत्र कुत्रापि गन्तुं शक्यते। मनसा से जव शब्दो यदा हि वायुना सह वेग शब्दः प्रयुक्तो अस्ति। एवमेव अस्माकं भाषायां या विधि शब्दावली वर्तते, यथा कस्टडी इत्यर्थे अभिरक्षा, रक्षा इत्यर्थे सेव इत्यर्थे रक्षा, प्रोफेक्शन इत्यर्थे संरक्षणं रक्षणं वा, सेफ्टी इत्यस्मिन् अर्थे सुरक्षा, डिफेंस इत्यस्मिन् अर्थे प्रतिरक्षा, सेफ गार्ड इत्यर्थं सुरक्षणम् इति शब्दः, पेट्रोनोज इत्यर्थे इति वाचकं संरक्षणम् इति शब्दः, प्रिजर्वेशन अस्मिन् अर्थे परिरक्षणम् इत्यादि शब्दाः, विविधाः शब्दाः अत्र वर्तन्ते। एवमेव ज्ञानं कृते नॉलेज,
नॉलेज इत्यस्मिन् अर्थे ज्ञानम, साइंस इत्यस्मिन् अर्थे विज्ञानम, विजडम इत्यस्मिन् अर्थे प्रज्ञानम, कॉग्निशन इत्यस्मिन् अर्थे संज्ञानम, रिकॉग्निशन इत्यस्मिन् अर्थे प्रत्यभिज्ञा, आइडेंटिटी इत्यर्थे अभिज्ञा, प्रूडेंस इत्यस्मिन् अर्थे प्रज्ञा, कॉग्निसेंस इत्यस्मिन् प्रसज्ञानम इत्यादयः विविधा शब्दाः अस्माकं भाषायां संलभ्यन्ते। संस्कृतस्य उपसर्गैः सर्वेषाम् अर्थछाया सूक्ष्मतया स्पष्टीकृता। अग्रिमं चलामः। एवमेव मेटाबॉलिज्म इति शब्दार्थे उपापचयः चयापचयः इति शब्दद्वयं स्वीकृतं। तत्र कस्मिन् सन्दर्भे कस्य शब्दस्य प्रयोगः स्यात् इत्यपि वयं जानीमः एव। भाषा सदैव परिवर्तनशीला, प्रयोग रूपेण परिष्कृता, परिशोधिता, संस्कृता, परिष्कृता, वर्धमाना चास्ति। परीक्षा अनन्तरं नवशब्दानां समावेशः अत्र आवश्यकः। ज्ञान विज्ञान शाखासु नवीना शोधा जायन्ते, नवसंज्ञा परिभाषा अभिव्यक्तेश्च उद्भूता भवति। कस्यापि भाषायाः अभिव्यक्तेः शब्दस्य अस्यां भाषायाम् अपि आवश्यकम् अस्ति। वयं यथावत् यादृशः ते सन्ति यथावत् तान् स्वीकुर्मः अथवा अनुदितं कृत्वा पर्याया निष्पादयामः। कंप्यूटर, फ्लॉपी, केबल, नेटवर्क इत्यादि शब्द विषये विचारं सञ्जातः। शब्दावली किं काश्यात् अत्र आयोगस्य निर्णयः सर्वोपरि स्वीकरणीयः। अनेके नवशब्दाः प्रचलने सन्दर्भे ये सब पर्यायाः हिंदी भाषायामपि आवश्यकं। यथा बद्धान् समये वयं ब्रूमः बूथ कैप्चरिंग इत्यस्मिन् के शब्दाः वयं प्रयोगं रिसैक्लिङ्ग् अनेकाः शब्दाः सन्ति। वयम् अस्माकं यः विषयः वर्तते छात्राणां तकनीकी विज्ञान महत्त्वम् अस्मिन् विषये किञ्चित् वच्मि। बिन्दुरूपेण प्रथमं वच्मि बिन्दुरूपेण तकनीक ज्ञानस्य आधुनिक शिक्षायां प्रयोगः। बिन्दुरूपेण कथयामि। तकनीकी ज्ञानं सम्प्रेषणस्य नवीनानि माध्यमानि सन्ति। विद्यार्थिनां ध्यानम् आकर्षयन्ति, केन्द्रितं च विदधाति। एवं शीघ्रतया तु वच्मि। अवगच्छन्ति श्रीमन्ते? हाँ, चलन्तु अग्रे शृणोमि। अहं चिन्तयामि यत् 10 निमेषानन्तरे एव पूर्णीय, अतः एव शीघ्रतया वचामि। तकनीकी ज्ञानस्य आधुनिकशिक्षायां प्रयोगः। तर्हि एतानि साधनानि सम्प्रेषणस्य नवीनानि माध्यमानि सन्ति। विद्यार्थिनां ध्यानम् आकर्षयन्ति, केन्द्रितं च विदधाति। एतानि नवीनसूचना आदाने सहायकानि सन्ति। दाने आदाने च अद्यतनीय शिक्षाक्रमे छात्राणां कृते तकनीकी ज्ञानम् आवश्यकमस्ति। एतत् शिक्षणकार्यम् उद्देश्यकेन्द्रितं, छात्रकेन्द्रितं च विदधाति। साधनमिदं पाठ्यप्रस्तुतीकरणे साहाय्यं करोति। एतत् शिक्षणकार्यं सरलं, सुगमं, रोचकं च विधाय छात्रज्ञाने तद् अनुभवे च वृद्धिं करोति। जनसञ्चार माध्यमेन दूरस्थक्षेत्रेषु युगपदेव भवन्तः तत्र उपस्थिताः सन्ति। अहम् अत्र अस्मि, अन्ये अत्र वाराणसी इत्यत्र सन्ति। अत्र जनसञ्चार माध्यमेन दूरस्थक्षेत्रेषु युगपदेव पत्राचार दूरस्थ शिक्षा प्रापणे एतानि साधनानि सहायकानि। छात्राणां कक्षाकार्यं सहभागितां सुनिश्चिनोति। टेलीविजन, रेडियो, कैसेट, वीडियो इत्यादि माध्यमेन सेवारत शिक्षकाणां कर्मचारिणां च कृते शिक्षायाम् अनावृतं विदधाति। शिक्षण प्रक्रिया रोचकं, प्रेरकं, सक्रियं च विदधन् शिक्षण गुणवत्तां वर्धयति। इदानीं वयं तकनीकी शिक्षा माध्यम कति प्रकारकाः इति विषये जानीमः। तकनीकी शिक्षा माध्यम प्रकाराः
त्रिप्रकार का सन्ति। प्रथम श्रव्यम, अन्यत् दृश्यम, अन्यच्च दृश्य श्रव्यम। तत्र श्रव्य साधनानि सन्ति रेडियो, ग्रामोफोन, लिग्वाफोन, टेप रिकॉर्डर। सभ्यतां श्रीबुद्ध विद्वद्या सभ्यतां अत्र रेडियो, ग्रामोफोन, लिग्वाफोन, टेप रिकॉर्डर इत्यादि करते हिंदी भाषा में क्या शब्द प्रयोग है? शब्द प्रयोजितवान। हिंदी भाषा के मध्य में तो ही ऐसे ही बहु प्रचलिता सन्ति। अतः यथावत् अहम उक्तवान् रेडियो, ग्रामोफोन, लिग्वाफोन, टेप रिकॉर्डर इत्यादि श्रव्य साधनानि। एवमेव शामपट्टम, चित्राणि, मानचित्राणि, प्रतिमा, मूर्तयः, लिपेट फलकम इत्यादि दृश्य साधनानि। एवमेव टेलीविजन, नाटकानि, चलचित्राणि, वीडियो इत्यादि श्रव्य द्रव्य उभयात्मकं साधनानि सन्ति। परम तकनीकी ज्ञानस्य संक्षेपेण वच्मि सीमाः अपि सन्ति। ते आपत्तयः सन्ति। यतोहि भावनात्मक संवेगात्मक क्षेत्रे योगदानम् एषां साधनानाम् अत्यन्तं सीमितम्। यतोहि भावनात्मक पक्षीय पक्षा शिक्षक सामुख्ये एव संभाविता। सर्व प्रकारक शिक्षाया समाधानं यः कपि प्रश्न स्यात्, जिज्ञासा स्यात्, मनसि कापि प्रश्न कोऽपि प्रश्न स्यात् तर्हि सर्व प्रकारक शिक्षाया समाधानम् अनेन माध्यमेन न जायते। अस्य प्रक्रियायां व्ययशीला। अतः सर्वे अस्माकं भारते सर्वेषां कृते सुलभा नास्ति। एवमेव शिक्षकेभ्यः प्रशिक्षणम् आवश्यकं। वयं जानीमः एव, अहमपि एको अस्मि, तन्मध्ये अहमपि एको अस्मि। सर्वे शिक्षका तादृशं न जानन्ति। कथा तकनीकी शिक्षा विषये अथ च ये संस्कृत विषयका सन्ति सर्वे तादृशं परिपक्वाः न सन्ति खलु। अतः शिक्षकेभ्यः प्रशिक्षणम् आवश्यकम्। प्रशिक्षणं विना कंप्यूटर, इंटरनेट इत्यादिना प्रयोगः शिक्षकेभ्यः सरलो नास्ति। तकनीज्ञानस्य किं महत्त्वम्? शिक्षण एतानि साधनानि शिक्षण प्रक्रियायां शिक्षकाणां शिक्षण प्रक्रियायां शिक्षक आगच्छति, विद्यार्थी आगच्छति, पाठ्यक्रमश्च एते शिक्षण प्रक्रियां समायान्ति। पूरा तो महोदय प्राचीन काल अब हाँ पूरा तो शिक्षा केंद्रिता आसीत्। ततः शिक्षा पाठ्यक्रम केंद्रिता जाता, पाठ्यक्रम केंद्रिता। इदानीं वर्तमान समये इयं शिक्षा बाल केंद्रिता वर्तते। तकनीकी ज्ञानं शिक्षणाय वैज्ञानिकं वस्तुनिष्ठं च निर्माणे सहायकमस्ति। विद्यार्थिनाम् आवश्यकतायाः आकांक्षायाः गवेषणे सहायकं। यः कोऽपि जिज्ञासु छात्रः यत् किमपि ज्ञातुम् इच्छति सः तत्र गूगल मध्ये, नेट् मध्ये, यूट्यूब् मध्ये इत्यादिकं कृते यत् किमपि तत्र गत्वा तत्र गवेषणां कर्तुं शक्यते। विद्यार्थिनाम् आवश्यकतायाः आकांक्षायाः च गवेषणे इदं सहायकं। शिक्षकस्य समयस्य तस्य शक्तेश्च यातां शक्तिः एक एव शिक्षकः पाठयति, इदं कार्यं करोति, तदपि कार्यं करोति, अत्रापि पाठयति, तत्रापि पाठयति, तस्य शङ्कासमाधानं करोति। अतः शिक्षकस्य समयस्य शक्तेश्च सदुपयोगे सहायकं। गुणात्मक नियन्त्रणं करोति, शिक्षणरतने उद्देश्यनिर्धारणे सहायकम्। शिक्षक छात्राणां व्यवहार बाध्या। शिक्षकः अत्र छात्राणां व्यवहारम् अध्ययनं करोति और अवांछित व्यवहार सुधाराय यत् किमपि यदि पश्यति अयम् अस्य कृते समीचीनं नास्ति, अवांछित व्यवहारस्य सुधाराय शिक्षकः प्रयतते। अध्यापकः अल्पसमये एव अल्पशक्त्या एव शक्त्या अधिकान् छात्रान् पाठयति। महोदय धन्यवादाः। भवन्तः सम्यक् रूपेण विविध विषय वस्तूनां
संक्षेपेण अत्र समाकलनं विधाय अत्र भवन्तः प्रस्तुतवन्तः। तत्र ये विशिष्य तकनीकी शब्दावली आयोग द्वारा यत् किमपि कार्यं कृतं तेषां सर्वेषां समाकलनं विधाय भवन्तः तत्र प्रस्तुतवन्तः। अतः भवतां कृते बहुशः धन्यवादाः।